श्रीकृष्णकर्णामृतम् तृतीय आश्वासः। अस्ति स्वस्त्ययनं समस्तजगतामभ्यस्तलक्ष्मीस्तनम् वस्तुद्वस्तरजस्तमोभिरनिशं न्यस्तं पुरस्तादिव हस्तोदस्तगिरीन्द्रमस्तकतरुप्रस्तारविस्तारित स्रस्तस्वस्तरुसूनसंस्तरलसत्प्रस्ताविराधास्तुतम् राधाराधितविभ्रमाद्भुतरसं लावण्यरत्नाकरम् साधारण्यपदव्यतीतसहजस्मेराननाम्बोरुहम् आलम्बे हरिनीलगर्वगुरुता सर्वस्वनिर्वापनम् बालं वैनविकं विमुग्धमधुरं मूर्धाभिषिक्तं महः कन्दर्प प्रतिमल्लकान्ति विभवं कादम्बिनी बान्धवं बृन्दारण्यविलासिनी व्यसनिनं वेषेण भूषामयं मन्दस्मेरमुकाम्बुजं मधुरिमव्यामृश्च बिम्बादरं वन्दे कन्दलितार्द्रयौवनवनं कैशोरकं शार्ङ्गिनः आमुक्तमानुषममुक्तनिजानुभावम् आरूढयौवनमगूढविदग्धलीलम् आमृश्च यौवनमनश्च किशोरभावम् आद्यं महः किमपि माद्यति मानसे मे ते भावा सकलजगति लोभनीय प्रभावाः नानातृष्णा सुहृदि हृदि मे काममाविर्भवन्तु वीणा वेणुक्वनितलसित स्मेरवक्त्रारविन्दान् नाहं जाने मधुरमपरं नन्दपुण्याम्बुराशेः सुकृतिभिरादृते सरसवेणुनिनादसुधा रसलहरी विहार निरवग्रह कर्णपुटे व्रजवरसुन्दरी मुखसरोरुह सन्मधुबे महसि कदानुमज्जति मदीयमिदं हृदयम् तृष्णातुरे चेतसि जृम्भमानं मुष्णन्मुहुर्मोहमहान्धकारम् पुष्णातु नः पुण्यदयैकसिन्धोः कृष्णस्य कारुण्यकटाक्षकेलिः निखिलागममौलिलालितं पदकमलं परमस्य तेजसः व्रजभुवि बहुमन्महेतरां सरसकरीश विशेषरूषितम् उदारमृदुलस्मित व्यधिकराभिरामाननं मुदा मुहुरुदीर्णया मुनिमनोऽम्बुजां रेडितं मदालसविलोचन व्रजवधूमुखास्वादितं कदानु कमलेक्षणं कमपि बालमालोकये व्रजजनमदयोषिल्लोचनोचिश्च शेषी कृतमतिचपलाभ्यां लोचनाभ्यामुभाभ्यां सकृदभिपरिपातुं ते वयं पारयामः कुवलयदलनीलं कान्तिपूरं कदानु घोषयोषिदनुगीतयौवनं कोमलस्तनितवेणुनिस्वनं सारभूतमभिरामसम्पदां दामतामरसलोचनं भजे लीलया ललितयावलम्बितं मूलगेहमिव मूर्तिसम्पदां नीलनीरदविकासविभ्रमं बालमेव वयमाद्रियामहे वन्दे मुरारे चरणारविन्द द्वन्द्वं दयादर्शित शैशवस्य वन्दारु बृन्दारक बृन्दमौली मन्दारमाला विनिमर्दबीरु यस्मिन् नृत्यति यस्य शेखरभरै क्रौञ्चद्विषच्चन्द्रकी यस्मिन् नृत्यति यस्य घोषसुरभिं जिघ्रन् वृषो दूर्जटेः यस्मिन् सज्जति यस्य विभ्रमगतिं वाञ्छन् हरे सिन्दूरः तद्बृन्दावनकल्पकद्रुमवनं तं वा किशोरं भजे अरुणादरामृतविशेषितस्मितं वरुणालयानुगतवर्णवैभवं तरुणारविन्ददलदीर्घलोचनं करुणालयं कमपि बालमाश्रये लावण्यवीचिरचिताङ्गभूषां भूषापदारोपितपुण्यबर्हां कारुण्यधारालकटाक्षमालां बालां भजे वल्लभवंसलक्ष्मीम्
मधुरैकरसं वपुर्विभोः मथुरावीतिचरं भजामहे नगरी मृगशाबलोचना नयनेन्दीवरवर्षवर्षितम् पर्याकुलेन नयनान्तविजृम्भितेन वक्त्रेण कोमलदरस्मितविभ्रमेण मन्त्रेण मञ्जुलतरेण च जल्पितेन नन्दस्य हन्दतनयो हृदयं दुनोति कन्दर्पकण्डूलकटाक्षबन्धीः इन्दीवराक्षिरभिलाषमानान् मन्दस्मिताधारमुकारविन्दान् वन्दामहे वल्लवधूर्तपादान् लीलाटोपकटाक्षनिर्भर परिष्वङ्गप्रसङ्गादिक प्रीते गीतिविभङ्गसङ्गदलसद्वेणुप्रणादामृते राधालोचनलालितस्य ललितस्मेरे मुरारेर्मुदा माधुर्यैकरसे मुकेन्दुकमले मग्नं मदीयं मनः शरणागतवज्रपञ्जरे शरणे शार्ङ्गधरस्य वैभवे कृपया धृतगोपविग्रहे कियदन्यन्मृगयामहे वयम् जगत्त्रयैकान्तमनोज्ञभूमि चेतस्य जस्रं मम सन्निधत्ताम् रमा समास्वादितसौकुमार्यम् राधास्तनाभोगरसज्ञमोजः वयमेते विश्वसिमः करुणाकरमूर्ति किं वदन्त्याङ्गे अपि च विभो तव ललिते चपलतरामतिरियं बाल्ये वत्सपालचरः कोऽपि वत्स श्रीवत्सलाञ्छनः उत्सवाय कदा भावीति उत्सुके मम लोचने मधुरिमभरिते मनोभिरामे मृदुलतरस्मितमुद्रिताननेन्दौ त्रिभुवननयनैकलोभनीये महसि वयं व्रजबाजिलालसा स्मः मुखारविन्दे मकरन्दबिन्दु निष्यन्दलीला मुरलीनिनादे व्रजाङ्गनापाङ्गतरङ्गभृङ्ग सङ्ग्रामभूमौ तव लालसा स्मः आताम्रायतलोचनांशुलहरी लीलासुधाभ्यायितैः गीताम्रेडितदिव्यकेलिभरितैः व्रजस्त्रीजनैः स्वेदाम्बगनभूषितेन किमपि स्मेरेण वक्त्रेन्दुना पादाम्बोजमृदुप्रचारसुभगं पश्यामि दृश्यं महः पाणौ वेणुः प्रकृतिसुकुमार आकृतौ बाल्यलक्ष्मीः पार्श्वे बालाः प्रणयसरस आलोकितापाङ्गलीलाः मौलौ बर्हं मधुरवदन अम्बोरुहे मौक्त्यमुद्रेति आर्द्राकारं किमपि कितवं ज्योतिरन्वेषयामः।